श्री दुर्गाष्टोत्तरशतनामस्तोत्रम् दुर्गा शिवामहालक्ष्मीर्महागौरी च चण्डिका सर्वज्ञा सर्वलोकेशी सर्वकर्मफलप्रदा सर्वतीर्थमयी पुण्य देवयो निरयो निजा भूमिजा निर्गुणाधारा शक्तिश्चानीश्वरी तथा निर्गुणा निरहङ्कारा सर्वगर्वविमर्दिनी सर्वलोकप्रियावाणी सर्वविद्याधिदेवता पार्वती देवमाता च वनीषा विन्ध्यवासिनी तेजोवती महामाता कोटिसूर्यसमप्रभा निरूपा च सदौजावर्णरूपिणी गुणाश्रया गुणमयी त्रयविवर्जिता सर्वसंहारकारिणी कर्म सर्वसंहार धर्म सर्वकर्मविवर्जिता कामाक्षी कामसंहत्री कामक्रोधविवर्जिता शाङ्करीशाम्भवीशान्त चन्द्रसूर्याग्निलोचना सुजया जयभूमिष्ठा जाह्नवीजनपूजिता शास्त्रमया नित्या शुभा चन्द्रार्धमस्तका भारती भ्रामरी कल्पा कराळी कृष्णपिङ्गळा ब्राह्मी नारायणी रौद्री चन्द्रामृतपरिश्रुता ज्येष्ठेम् दिरा महामाया जगत्तृष्ट्याधिकारिणी ब्रह्माण्डकोटिसंस्थाना कामिनी कमलानया का क्त्यायनीकलातीता कालसंहारकारिणी योगनिष्ठा योगिगम्या योगिध्येया तपस्विनी ज्ञानरूपानिराकार भक्ताभीष्ठफलप्रदा भूतात्मिका भूतमाता भूतेशा भूतदारिणी स्वधा नारीमद्यगता षडाधारादिवर्तिनी मोहदां शुभवा शुभ्रा मात्रा निरालसा निम्नगानिलसङ्काश नित्यानन्दाहरापरा सर्वज्ञानप्रदानन्ता, सत्यार्दुर्लभरूपिणी सरस्वती सर्वगता सर्वाभीष्टप्रदायिनी एति श्री दुर्गा अष्टोत्तर शतनाम स्तोत्रम श्री दुर्गा सप्त श्लोकी शिव उवाच देवी त्वं भक्त सुलभे सर्व कार्य विधायिनी कलोहि कार्य सिद्ध यर्तम ब्रूहि यत्नतः देव उवाच देव प्रवक्ष्यामि कलौ सर्वेष्ठसाधनम् मया तवैव स्नेहेनाप्यम्बास्तुतिः प्रकाश्यते अस्य श्रीदुर्गासप्तश्लोकीस्तोत्रमन्त्रस्य नारायणऋषिः अनुष्ठुप्छन्दः श्री महासरस्वत्यो महा महा देवता श्रीदुर्गाप्रीत्यर्थम् दुर्गा पाठे सप्तलोकुर्गा विनियना चेतांसी देवी भगवती ही सा भगवतीकृष्य मोहाया महाम्छती दुर्गें स्मृता हरसी भीतिमशेषजंतु स्वस्थ स्मृता मतिमतीव शुभा ददासी दारिद्र्यदुःखभयहारिणी कात्वदन्य सर्वोपकारकरणाय सदाद्रचित्ता सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये प्रयम्बके गौरि नारायणी नमोऽस्तु ते शरणागतदीनार्ता परित्राणपरायणे सर्वस्यार्ति हरे देवी। नारायणी नमोस्तु ते सर्वस्वरूपे सर्वेशे सर्वशक्तिसमन्विते भयोभ्रस्त्राहिनो देवी दुर्गे देवी नमोस्तु ते रोगानशेषानः पहंसि तुष्ठा रुष्ठा कामान् सकलानभीष्टान् न विपन्नराणाम् त्वामाश्रिता ह्याश्रयतां प्रयान्ति सर्वबाधाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव त्वया कार्यामस्मद्वैरी विनाशनम् इति श्रीदुर्गासप्तश्लोकी